भक्तामरप्रणतमौलिमणिप्रभाला मुद्योतकन्दलितपापतमोवितानम् सम्यक् प्रणम्य जिनपादयुगं युगादा वालम्बनं भवजले पतताञ्जनानाम् यः संस्तुतः सकलवाङ्मयतत्त्वबोधा दुद्भूतबुद्धिपटुभिः सुरलोकनाथैः स्तोत्रैर्जगत्त्रितयचित्तहरैरुदारैः स्तोष्ये किलाहमपि तं प्रथमं जिनेन्द्रम्। बुद्ध्या विनापि विबुधार्चितपादपीठ स्तोतुं समुद्यतमतिर्विगतत्रपोऽहम् बालं विहाय जलसंस्थितमिन्दुबिम्ब मन्यः क इच्छति जनः सहसा ग्रहीतुम्। वक्तुं गुणान् गुणसमुद्रशशाङ्ककान्तान् कस्ते क्षमः सुरगुरुप्रतिमोऽपि बोध्या। कल्पान्तकालपवनोद्धतनक्रचक्रम् को वा तरीतुमलमम्बुनिधिं भुजाभ्याम्। सोऽहं तथापि तव भक्तिवशान्मुनीश कर्तुं स्तवं विगतशक्तिरपि प्रवृत्तः। प्रीत्यात्मवीर्यमविचार्य मृगो मृगेन्द्रम् नाभेति किन्निजशिशोः परिपालनार्थम्। अल्पश्रुतं श्रुतवतां परिहासधाम त्वद्भक्तिरेव मुखरी कुरुते बलान्मां। यत्कोकिलः किल मधौ मधुरं विरोति तच्चाम्रचारुकलिकानिकरैकहेतो। त्वत्संस्तवेन भवसन्तति सन्निबद्धम् पापं क्षणाच्छयमुपैति शरीरभाजाम्। आक्रान्तलोकमलिनीलमशेषुमाशु सूर्यांशुभिन्नमिव शार्वरमन्धकारम्। मत्वेति नाथ तव संस्तवनं मयेद मारभ्यते तनुधियापि तव प्रभावात्। चेतो हरिष्यति सतां नलिनी दलेषु मुक्ता फलद्युतिमुपैति न नूदबिन्दुः। आस्तान्तवस्तवनमस्तसमस्तदोषम् त्वत्सङ्कथापि जगतां दुरितानि हन्ति। दूरे सहस्रकिरणः कुरुते प्रभैव पद्माकरेषु जलजानि विकासभाञ्जी। नात्यद्भुतं भुवनभूषणभूतनाथ भूतैर्गुणैर्भुवि भवन्तमभीष्टुवन्तः। तुल्या भवन्ति भवतो ननु तेन किं वा भूत्याश्रितं य इह नात्मसमं करोति। दृष्ट्वा भवन्तमनिमेषविलोकनीयम् नान्यत्र तोषमुपयाति जनस्य चक्षुः। पीत्वा पयः शशिकरद्युतिदुग्धसिन्धोः क्षारञ्जलं जलनिधेरसितुं कैच्छे। यैषान्तरागरुचिभिः परमाणुभिस्त्वम्। निर्मापितस्त्रिभुवनैकललामभूत्। तावन्त एव खलु तेऽप्यणवः पृथिव्याम् यत्ते समानमपरन्न हि रूपमस्ति। वक्त्रं क्व ते सुरनरोरगनेत्रहारी निःशेष निर्जित जगत्त्रितयोपमानम्। बिम्बं कलङ्कमलिनं क्व निशाकरस्य यद्वासरे भवति पाण्डुपलाशकल्पम्। सम्पूर्णमण्डल शशाङ्ककलाकलाप शुभ्रा गुणास्त्रिभुवनं तव लङ्घयन्ति। ये संश्रितास्त्रिजगदीश्वरनाथमेकम् कस्तान्निवारयति सञ्चरतो यथेष्टम्। चित्रं किमत्र यदि ते त्रिदशाङ्गनाभिर्नीतं मनागपि मनो न विकारमार्गम्। कल्पान्तकालमरुता चलिताचलेन किं मन्दराद्रिशिखरं चलितं कदाचित्। निर्धूमवर्तिरपवर्जिततैलपूरः कृत्स्नं जगत्त्रयमिदं प्रकटीकरोषि। गम्यो न जातु मरुताञ्चलिताचलानां दीपोपरस्त्वमसि नाथ जगत्प्रकाशः। नास्तं कदाचिदुपयासि न राहुगम्यः स्पष्टीकरोषि सहसा युगपज्जगन्ति। नाम्भोधरोदरनिरुद्धमहाप्रभावः सूर्यातिशायि महिमासि मुनीन्द्रलोके। नित्योदयं दलितमोहमहान्धकारम् गम्यं न राहुवदनस्य न वारिदानाम्। विभ्राजते तव मुखाब्जमनल्पकान्ति विद्योतयज्जगदपूर्वशशाङ्कबिम्बम्। किं शर्वरीषु शशिनः निविवस्वता वा युष्मन्मुखेन्दुदलितेषु तमः सुनाथ। निष्पन्नशालिवनशालिनि जीवलोके कार्यं कियज्जलधरैर्जलभारनम्रै। ज्ञानं यथा त्वयि विभाति कृतावकाशम् नैवं तथा हरिहरादिषु नायकेषु। तेजोस्फुरन् मणिषु याति यथा महत्त्वम् नैवं तु काचशकले किरणाकुलेऽपि। मन्ये वरं हरिहरादय एव दृष्टा दृष्टेषु येषु हृदयं त्वयि तोषमेति। किं वीक्षितेन भवता भुवि येन नान्यः कश्चिन्मनो हरति नाथ भवान्तरेऽपि। तेनांशतानि शतशो जनयन्ति पुत्रान् नान्यासु त्वदुपमं जननी प्रसूता। सर्वादिशो दधति भानि सहस्ररश्मिम् प्राच्यैव दिग्जनयति स्फुरदंशुजालम्। त्वामामनन्ति मुनयः परमं पुमांस मादित्यवर्णममलं तमसः पुरस्तात्। उपलभ्य जयन्ति मृत्युम्। नान्यः शिवः शिवपदस्य मुनीन्द्रपन्था। त्वामव्ययं विभुमचिन्त्यमसङ्ख्यमाद्यम् ब्रह्माण्डमीश्वरमनन्तमनङ्गकेतुम् योगीश्वरं विदितयोगमनेकमेकम् ज्ञानस्वरूपममलं प्रवदन्ति सन्तः। बुद्धस्त्वमेव विबुधार्चितबुद्धिबोधात् त्वं शङ्करोऽसि भुवनत्रयशङ्करत्वात्। धातासि धीर शिवमार्गविधेर्विधानात् व्यक्तं त्वमेव भगवन् पुरुषोत्तमोऽसि। तुभ्यं नमस्त्रिभुवनार्तिहराय नाथ। तुभ्यं नमः क्षितितलामलभूषणाय। तुभ्यं नमस्त्रिजगतः परमेश्वराय। तुभ्यं नमो जिनभवोदधिशोषणाय। को विस्मयोऽत्र यदि नाम गुणैरशेषैस्त्वं संश्रितो निरवकाशतया मुनीश। दोषैरुपात्त विविधाश्रयजातगर्वैः स्वप्नान्तरेऽपि न कदाचिदपीक्षितोऽसि। उच्चैरशोकतरुसंश्रितमुन्मयोख मा भाति रूपममलं भवतो नितान्तम्। स्पष्टोल्लसत्किरणमस्ततमो वितानम् बिम्बं रवेरिव पयोधर पार्श्ववर्ती। सिंहासने मणिमयूखशिखा विचित्रे विभ्राजते तव वपुः कनकावदातम्। बिम्बं वियत् विलसदंशुलतावितानम् तुङ्गोदयाद्रिशिरसीव सहस्ररश्मिः। कुन्दावदात चलचामरचारुशोभम् विभ्राजते तव वपुः कलधौतकान्तम्। उद्यच्छशाङ्कशुचिनिर्झरवारिधार मुच्चैस्तटन् सुरगिरेरिव शातकौम्भम्। छत्रत्रयं तव विभाति शशाङ्ककान्त मुच्चैस्थितं स्थगितभानुकरप्रतापम्। मुक्ताफलप्रकरजालविवृद्धशोभम् प्रख्यापयत्रिजगतः परमेश्वरत्वम्। गम्भीरताररवपूरितदिग्विभागस्त्रैलोक्यलोकशुभसङ्गमभूतिदक्षः। सद्धर्मराज जय घोषण घोषकः सन् खेतुन्दुभिर्ध्वनति ते यशसः प्रवादी। मन्दार सुन्दर नमेरु सुपारिजात सन्तानकादि कुसुमोत्कर वृष्टिरोत्था। गन्धोदबिन्दु शुभमन्द मरुत्प्रपाता दिव्यादिवः पतति ते वचसान्ततिर्वा। शुम्भत्प्रभावलय भूरि विभाविभोस्ते लोकत्रये द्युतिमतां द्युतिमाक्षिपन्ति। प्रोद्यद्दिवाकर निरन्तर भूरि संख्या दीप्त्या जयत्यपि निशामपि सोम सौम्या। स्वर्गापवर्गगम मार्ग विमार्गणेष्ट सद्धर्म तत्त्व कथनैकपटुस्त्रिलोक्यः दिव्यध्वनिर्भवति ते विशदार्थ सर्व भाषा स्वभाव परिणाम गुणैः प्रयोज्यः। उन्निद्र हेम नव पङ्कज पुञ्ज कान्ति पर्युल्लसन्नखमयूख शिखाभिरामो पादौ पदानि तव यत्र जिनेन्द्र दत्तः पद्मानि तत्र विबुधाः परिकल्पयन्ति। इत्थं यथा तव विभूतिरभूज्जिनेन्द्र धर्मोपदेशन विधौ न तथा परस्य यादृक् प्रभा दिनकृतः प्रहतान्धकारा तादृक् कुतो ग्रहगणस्य विकासिनोऽपि। ज्योतन्मदा विलविलोलकपोलमूल मत्तभ्रमत् विवृद्धिकोपम् ऐरावताभमिभमुद्धतमापतन्तम् दृष्ट्वा भयं भवति नो भवदाश्रितानाम्। भिन्नेभ कुम्भगलदुज्ज्वलशोणितात् मुक्ताफलप्रकरभूषितभूमिभागः बद्धक्रमः क्रमगतं हरिणाधिपोऽपि नाक्रामति क्रमयुगाचलसंश्रितन्ते। कल्पान्तकालपवनोद्धतवह्निकल्पम् दावानलञ्ज्वलितमोज्ज्वलमोस्फुलिङ्गम् विश्वञ्जिघत्सुमिव सम्मुखमापतन्तम् त्वन्नाम कीर्तनजलं शमयत्यशेषम्। रक्तेक्षणं समदकोकिलकण्ठनीलम् क्रोधोद्धतं फणिनमुत्फणमापतन्तम् आक्रामति क्रमयुगेन निरस्तशङ्कस्त्वन्नामनागदमनीरति यस्य पुंसः। वल्गत्तुरङ्गगजगर्जित भीमनाद माजौबलं बलवतामपि भूपतीनाम् उद्यत्तिवाकर्मयूखशिखापवेत्तम् त्वत्कीर्तनात्तम इवाशुभिदामुपैति। कुन्ताग्रभिन्न गजशोणितवारिवाह वेगावतार तरणातुरयोध भीमे युद्धे जयं विजित दुर्जय जेय पक्षास्त्वत्पादपङ्कजवनाश्रयिणो लभन्ते। अम्भोनिधोक्षुभितभीषण नक्रचक्र पाठीन पीठ भयदोल्बणवाडवाग्नो रङ्गत्तरङ्गशिखरस्थितयान पात्रास्त्रासं विहाय भवतः स्मरणाद् व्रजन्ते। उद्भूत भीषण जलोदर भारभुग्नः शोच्यान्दशामुपगताश्च्युत जीविताशाः त्वत्पादपङ्कज। गजरजोऽमृतदीग्धदेहा मर्त्या भवन्ति मकरध्वजतुल्यरूपाः। आपादकण्ठमुरुशृङ्खलवेष्टिताङ्गा गाढं बृहन्निगडकोटिनिकृष्टजङ्घा त्वन्नाम मन्त्रमनिशं मनुजाः स्मरन्तः सद्यः स्वयं विगतबन्धभया भवन्ति। मत्तद्विपेन्द्र मृगराज दवानलाहि सङ्ग्राम वारिधि महोदर बन्धनोत्थम् तस्याशु नाशमुपयाति भयं भियेव यस्तावकंस्तवमिमं मतिमानधीते। स्तोत्रसृजन् तव जिनेन्द्र गुणैर्निबद्धा भक्त्या मया विविधवर्णविचित्रपुष्पा धत्ते जनो य इह कण्ठगता मजस्रम् तं मानतुङ्गमवशासमुपैति लक्ष्मीः तं मानतुङ्गमवशासमुपैति लक्ष्मीः तं मानतुङ्गमवशासमुपैति लक्ष्मीः।